ओम शुक्लाम्बरधरम विधाज हृदय विश्वेशम विधाज गुरुवंदनम बालानां सुखबोधाय क्रियते रक्तसंग्रहः अखिलागम संसार श्रीकृष्णाख्यं परम ध्यात्वा गोवर्धनसुधी स्तनुते न्यायबोधिनी त्रेतात्पर्यन्तं कारणस्य लक्षणं किं कार्यस्य च लक्षणं किं इति जातम्। कार्यं नाम प्रागभाव प्रतियोगी इति पर्यन्तं जातम्। इत उत्तरम् अस्ति कारणस्य त्रैविध्यं, कारणस्य प्रभेदाः उच्यन्ते अत्र। कारणं त्रिविधं समवायि असमवायि निमित्तभेदात् इति, समवायि असमवायि निमित्तम् इति त्रिविधं कारणं, समवायि कारणं असमवायि कारणं निमित्त कारणं इति उच्यते। तत्र समवायि कारणं नाम किम् इति चेत् उच्यते यत् समवेतं कार्यं उत्पद्यते तत् समवायि कारणं, यत् समवेतं कार्यं उत्पद्यते, कार्यं यत् समवेतं सदुत्पद्यते तत् समवायि कारणं। नाम यस्मिन् समवेतं सत् कार्यं उत्पद्यते तत् समवायि कारणं इत्यर्थः। अत्र यदि प्राक् कदाचित् आगतं वा अथवा तर्कप्रवेशे वा आगतं स्यात्, समवेतं समवायि अनयोः भेदः उक्तः। समवेतं नाम समवायसम्बन्धप्रतियोगी इत्यर्थः, समवायी नाम समवायसम्बन्ध अनुयोगी इत्यर्थः। तथा च यस्मिन् समवेतं समवायसम्बन्धेन सम्बद्धं सत् कार्यम् उत्पद्यते, तस्य अर्थः कः, यस्मिन् समवायसम्बन्धेन कार्यम् उत्पद्यते तत् समवायिकारणम् इति। तथा च यत् समवेतं कार्यमुत्पद्यते तत् समवायिकारणं, समवायीति समवायिकारण कारण असमवायिकारण निमित्तकारणभेदात् त्रिविधं कारणं त्रिविधं, समवायिकारणं लक्षयति यत् समवेतमिति। यस्मिन् समवेतं सत् समवायसम्बन्धेन वर्तमानं सत् कार्यमुत्पद्यते तत् समवायिकारणम्। उदाहरति यथा तन्तवः पटस्य, तन्तवः पटस्य समवायिकारणं भवति। तन्तव येषु तन्तुषु समवायेन सम्बद्धं सत् पटात्मककार्यमुत्पद्यते तत् तन्तवः समवायिकारणमित्यर्थः। तथा च पटं प्रति तन्तुः कीदृशं कारणं, पटं प्रति तन्तुः समवायिकारणं किमर्थम् इति चेत् तन्तुषु समवायसम्बन्धेन खलु पटः उत्पद्यते, अतः पटः पटं प्रति तन्तुः समवायिकारणम्। अस्यैव लक्षणमप्युच्यते। इदानीं सामान्यलक्षणं, सामान्यलक्षणं नाम सर्वेषु समवायिकारणेषु विद्यमानं लक्षणं किम् इति चेत् समवायसम्बन्धावच्छिन्नकार्यतानिरूपित तादात्म्यसम्बन्धावच्छिन्नकारणत्वं समवायिकारणत्वं। किं समवायसम्बन्धावच्छिन्नकार्यतानिरूपित तादात्म्यसम्बन्धावच्छिन्नकारणताश्रयत्वम्। इदानीम् अवच्छिन्नत्वम् इत्यादिकम् आरब्धम्, इतः प्रभृति बहुत्र भवति। अतः अवच्छिन्नत्वम् अवच्छेदकत्वम् इति यत् तर्कप्रवेशे आदौ उक्तं तदिदानीं पुनः अपेक्षितं चेत् पुनरेकवारं तदपि एकवारं पश्यन्तु। यदि कार्यं पटः कार्यं चेत् कार्यता पटनिष्ठा भवति खलु, कार्यतावच्छेदकं पटत्वं भवति। एवमेव कार्यतावच्छेदकः सम्बन्धोऽपि भवति। किमर्थम् इति चेत् यत्र कार्यता तत्रैव सम्बन्धः अस्ति, यथा पटे पटत्वमस्ति कार्यत्वमस्ति इत्यतः कार्यतायाः अवच्छेदकः भवति पटत्वं यथा, तद्वदेव पटे एव पटत्वमिव समवायसम्बन्धोऽप्यस्ति, अतः समवायसम्बन्धः कार्यता अवच्छेदकसम्बन्धः अपि भवति। तथा च समवायसम्बन्धावच्छिन्नकार्यतानिरूपिता या तादात्म्यसम्बन्धावच्छिन्ना कारणता, तादृशकारणता यत्र विद्यते तत् समवायिकारणं भवति। इदानीं तन्तवः तन्तुषु केन सम्बन्धेन विद्यते, तन्तवः तन्तुषु नाम स्वं स्वस्मिन् केन सम्बन्धेन विद्यते इत्युक्तौ तादात्म्यसम्बन्धेन विद्यते। तादात्म्यं सः एव आत्मा, यस्य सः तदात्मा, तस्य भावः तादात्म्यम्। तथा च स एव आत्मा नाम स्वस्यैव स्वरूपमस्ति,
तथा च तादात्म्य सम्बन्धेन किं कुत्र भवति स्वस्मिन् स्वं भवति इत्यर्थः तथा च तन्तवः स्वेषु नाम तन्तुष्वेव केन सम्बन्धेन विद्यन्ते इत्युक्तौ तादात्म्य सम्बन्धेन तथा च तादात्म्य सम्बन्धावच्छिन्ना कारणता नाम कारणता कुत्र विद्यते तन्तुषु विद्यते तत्रैव तादात्म्य सम्बन्धोऽपि विद्यते तथा च इदानीं कारितावच्छेदकसम्बन्धः समवायः कारणतावच्छेदकसम्बन्धः तादात्म्यम् इति अत्र ज्ञातव्यं तथा च समवायसम्बन्धावच्छिन्नकार्यतानि रूपित तादात्म्यसम्बन्धावच्छिन्नकारणता यत्र विद्यते तत् समवायिकारणं यथा तन्तुपटस्थले पटत्वावच्छिन्नसमवायसम्बन्धावच्छिन्नकार्यतानि रूपित तादात्म्यसम्बन्धावच्छिन्नकारणता समवाय सम्बन्धावच्छिन्न पटत्वावच्छिन्न कार्यतानि रूपित तादात्म्य सम्बन्धावच्छिन्न कारणता तन्तुषु विद्यते तदेव पठामः अत्र कथमस्ति समवा सामान्य रक्षणं तु समवाय सम्बन्धावच्छिन्न कार्यतानि रूपित तादात्म्य सम्बन्धावच्छिन्न कारणत्वं समवाय कारणत्वम् इति समवाय सम्बन्धेन घटाद्यधिकरणे कपालादौ अत्र घटपटस्थले उच्यते घटस्थले उच्यते समवाय सम्बन्धेन घटाद्यधिकरणे कपालादौ कपालादेः तादात्म्य सम्बन्धेनैव कारणत्वं कारणत्वात् समवाय सम्बन्धावच्छिन्न घटत्वाद्यवच्छिन्न कार्यतानि रूपित तादात्म्य सम्बन्धावच्छिन्न कपालत्वाद्यवच्छिन्न कारणतायाः कपालादौ सत्वात् लक्षण समन्वयः अवगतं वा अत्र समवायिसम्बन्धः कथं वक्तुं शक्यः नाम पटे तन्तूनां समूहः वर्तते तर्हि तत्र समूहे तु संयोगः न न न पटे तन्तूनां समूहः नास्ति तन्तुषु पटः अस्ति कदापि पटे तन्तवः न सन्ति इदानीं पटे इति सप्तम्याः अधिकरणत्वमर्थः किं कस्य अधिकरणं तन्तुषु पटो विद्यते वा पटः पटेषु तन्तुः विद्यते वा तन्तुभिः पटः निर्मितो वा पटेन तन्तुर्निर्मितो वा तन्तुभिः पटः निर्मितः अतः तन्तुष्वेव पटः भवति कदापि यदा कदापि वा भवति किन्तु अत्र समवायिसम्बन्धः कथं भवति नाम तत्तु छेत्तुम् अवयव अवयविनोः सम्बन्धः समवायः किम् अवयव अवयविनोः अवयवः तन्तुः नाम किम् पटस्य अवयवः पटस्य अवयवः पटः अवयवी भवति तन्तुरूप अवयवविशिष्टः भवति तर्हि अवयव अवयविनोः विद्यमानः सम्बन्धः समवायः इदानीम् अस्माकमपि अवयवाः सन्ति इदं शरीरम् अवयवी केन सम्बन्धेन हस्तः शरीरे विद्यते इत्युक्तौ संयोगसम्बन्धेन नास्ति समवायसम्बन्धेन अवगतं वा अतः अत्र समवायसम्बन्धः अवयवावयविनोः समवाय एवमेव कपालघटयोः कपालः कपाले घटः विद्यते तर्हि केन सम्बन्धेन समवायसम्बन्धेन अतः इदानीम् इदं द्रष्टव्यं समवायसम्बन्धावच्छिन्न घटत्वावच्छिन्न कार्यतानि रूपित तादात्म्यसम्बन्धावच्छिन्न कपालत्वावच्छिन्न कारणताश्रयत्वं कपाले इत्यतः घटं प्रति कपालः समवायिकारणम् एवमेव पटस्थले समवायसम्बन्धावच्छिन्न पटत्वावच्छिन्न कार्यतानि रूपित तादात्म्यसम्बन्धावच्छिन्न तन्तुत्वावच्छिन्न कारणताश्रयत्वं तन्तौ अतः तन्तुः पटं प्रति समवायिकारणम् इत्येवमेव रूपेण सर्वत्र तर्हि सर्वत्रापि पुनः पञ्चपञ्च उदाहरणानि चिन्तनीयानि तदानीम् अयम् इदानीं समवायिकारणत्वं नाम किम् इत्युक्तौ झटिति किमागन्तव्यं यत् समवेतं कार्यमुत्पद्यते तत् समवायिकारणमित्युक्त्वा निष्कृष्टलक्षणमिदं समवायसम्बन्धावच्छिन्न कार्यतानि रूपित तादात्म्यसम्बन्धावच्छिन्न कारणता समन्वयः कुत्र घटकपालयोः घटं प्रतिकपालः समवायिकारणं समवायसम्बन्धावच्छिन्न घटत्वावच्छिन्न कार्यतानि रूपित तादात्म्यसम्बन्धावच्छिन्न कपालत्वावच्छिन्न कारणताश्रयत्वं कपाले इत्यतः घटं प्रतिकपालः समवायिकारणम् इत्येतावत्पर्यन्तं वक्तव्यम् समवायेन जन्यभावत्वावच्छिन्नं प्रति तादात्म्यसम्बन्धेन द्रव्यस्यैव हेतुत्वात् जन्यभावेषु द्रव्यगुणकर्मसु त्रिषु द्रव्यमेव समवायिकारणम् इदं
किञ्चित् नूतनमुच्यते अत्र. तत्र नूतनशब्दवत् भाति किं जन्यभाव इति. जन्यभावत्वावच्छिन्नं प्रति नाम जन्यभावसामान्यं प्रति. इदानीं पश्यन्तु, द्रव्येषु अथवा द्रव्येषु इति मास्तु, पदार्थेषु भावपदार्थाः के? भावपदार्थाः. अभावातिरिक्ताः सर्वे भावपदार्थाः. द्रव्यगुणकर्मसामान्यविशेषसमवायाः एते सर्वेपि भावपदार्थाः. नाम विद्यन्ते वा न वा? कुत्रचित् विद्यमानाः एते. भावशब्दस्य कोऽर्थः? भवनं भावः इत्येव खलु. सत्ता नाम यस्य सत्ता विद्यते सः भावः. अभावः नाम यत्र यद् नास्ति तद् अभावः खलु, तत् सः अभावः भवति. तथा च अभावातिरिक्तः सर्वेपि भावपदार्थाः. पुनः पश्यन्तु, भावेषु उत्पत्तिशालिनः के भवन्ति, नाम ये केषाम् उत्पत्तिर्भवति भावेषु, केषाम् उत्पत्तिर्भवति? सामान्यं नाम जातिः. जातिः नित्यं, समवायः नित्यः. विशेषः इति कुत्र विद्यते इत्युक्तं परमाणुषु विद्यते, अतः सोऽपि नित्यः. अतः एतेषाम् अनित्यत्वं न, नाम उत्पद्यमानत्वं नास्ति. नित्यानाम् उत्पत्तिर्न सम्भवति. तर्हि केषाम् उत्पत्तिः? द्रव्यगुणकर्मणामेव उत्पत्तिः. द्रव्यस्य गुणस्य कर्मणः. तेष्वपि पुनः द्रव्यं पुनः द्रव्येष्वपि पुनः नित्यद्रव्याणि सन्ति. आकाशकालदिगात्ममनांसि नित्यद्रव्याणि. एवं पृथिव्यादिचतुष्टय परमाणवः अपि नित्यद्रव्याण्येव. अतः इदानीं जन्यभाव इति द्वयं निवेशितं. जन्यत्वं भावत्वम् इदं द्वयं कुत्र अस्ति इत्युक्तौ, येषां द्रव्यगुणकर्मणाम् उत्पत्तिर्भवति तेषामेव जन्यभावत्वम्. येषां द्रव्यगुणकर्मणाम् उत्पत्तिर्भवति तेषामेव जन्यभावत्वम्. तत्र कश्चन नियमः क्रियते, जन्यभावत्वावच्छिन्नं प्रति नाम जन्यभावसामान्यं प्रति इत्यर्थः. नाम यावज्जन्यभावं प्रति साकल्येन किं समवायिकारणं भवति इत्युक्तौ, द्रव्यमेव समवायिकारणं भवति. द्रव्यमेव समवायिकारणं भवति, तदेव उच्यते. समवायेन जन्यभावत्वावच्छिन्नं प्रति, समवायसम्बन्धेन जन्यभावसामान्यं प्रति तादात्म्यसम्बन्धेन द्रव्यस्यैव हेतुत्वात्. द्रव्यमेव तत्र हेतुर्भवति इत्यतः. नाम तादात्म्येन द्रव्यस्यैव हेतुत्वादित्वेन किमागतं? समवायसम्बन्धेन तं प्रति तादात्म्येन अस्य कारणत्वम् इत्युक्तौ, इदं समवायिकारणं भवति. तथा च समवायेन जन्यभावसामान्यं प्रति द्रव्यस्यैव समवायिकारणत्वम्. अतः घटगतरूपं प्रति कस्य समवायिकारणत्वं? घटस्यैव समवायिकारणत्वम्. अत एव यथा तन्तवः पटश्च, पटश्च स्वगतरूपादेः इति तर्कसङ्ग्रहे अस्ति. तन्तवः पटस्य, पटश्च नाम तन्तवः पटस्य समवायिकारणं, तद्वदेव पटश्च स्वगतरूपादेः समवायिकारणम्. पटः पटगतरूपं प्रति समवायिकारणं भवति इत्युच्यते. तदेव किमर्थं पटः समवायिकारणं भवति पटगतरूपं प्रति इति चेत्, अयं नियमः, समवायेन जन्यभावत्वावच्छिन्नं प्रति तादात्म्येन सम्बन्धेन द्रव्यस्यैव हेतुत्वात्, जन्यभावेषु द्रव्यगुणकर्मसु त्रिषु द्रव्यमेव समवायिकारणम्, अतो गुणादावपि द्रव्यमेव समवायिकारणम् इत्याशयेनाः पटश्च स्वगतरूपादेरिति, स्वगतरूपादेरपि समवायिकारणमित्यनुषज्यते. अत एव तस्यापि समन्वयः क्रियते, समवायेन पटादिगतरूपादिकं प्रति तादात्म्येन पटादेरेव हेतुत्वात्, समवायसम्बन्धावच्छिन्न रूपत्वाद्यवच्छिन्न कार्यतानि रूपित तादात्म्यसम्बन्धावच्छिन्न कारणताश्रयत्वं
पटादावस्तीति लक्षण संगति अद्य किंचित बहु नूतनम आगतम बहु आगतम समवाय संबंधावच्छिन्न पट रूपत्वावच्छिन्न पट रूपं प्रति पटः समवाय कारणं पट रूपं प्रति पटः समवाय कारणं समवाये समवाय संबंधावच्छिन्न रूपत्वावच्छिन्न कार्यतानि रूपित तादात्म्य संबंधावच्छिन्न कारणतः रूपं नाम किमपि नास्ति वर्णः कलर वर्णः कुत्र विद्यते एवं सन्देहः अस्ति पदार्थे हा तदेव तर्हि केन संबंधेन समवायसंबंधेन केन तर्हि उत्पद्यते कुत्र पटे पटरूपं कुत्र उत्पद्यते पटे उत्पद्यते तर्हि पटरूपं प्रति किं कारणं पटः कारणं पटं प्रति किं कारणं त्वन्तवः कारणं अत्र किं सन्देहः अस्ति कः सन्देहः किम् एकवारं केवलं तत्र ऊहा अपेक्षते अस्माकम् इमेजिनेशन् इत्युच्यते खलु तदपेक्षते मम पटस्य उत्पत्तौ प्रोडक्षन् मध्ये किम् अपेक्षते तन्तवः अपेक्षन्ते किन्तु पटरूपं प्रति किम् अपेक्षते आदौ पटरूपस्य आश्रयः किञ्चित् अपेक्षते आधारः किम् आश्रित्य पटरूपं तिष्ठति पटमाश्रित्येव खलु तिष्ठति पटमाश्रित्य अतः पटं तत्र पटः तत्र समवायिकारणं भवति असमवायिकारणम् अन्यदस्ति तदा इदानीं समवायिकारणम् अवगम्यते चेत् तदुत्तरम् असमवायिकारणम् अन्यथा पुनः तत्र पुनः कन्फ्यूजन् भविष्यति अतः आदौ एतावत्पर्यन्तं समवायिकारणं किम् आश्रय नाम किमाश्रित्य पटः तिष्ठति तन्तूनाश्रित्य तिष्ठति अतः तन्तवः तत्र समवायिकारणं किमाश्रित्य पटगतरूपं तिष्ठति पटमाश्रित्य तिष्ठति अतः अतः पटरूपं प्रति पटः समवायिकारणं केन सम्बन्धेन आश्रित्य तिष्ठति इत्यपि तत्र अपेक्षते समवायसम्बन्धेन चेदेव अन्यथा कालिकसम्बन्धश्चेत् सर्वोपि कालाधारः सर्वस्यापि कालः एव आधारः भवति कालिकसम्बन्धे अतः कालकसम्बन्धेन समवायसम्बन्धेन किम् आश्रित्य तिष्ठति यदाश्रित्य तिष्ठति तद् तत् तस्य समवायिकारणम् इति वक्तुं शक्यते अवगतं वा तथा च एवं रीत्या पञ्च पञ्च उदाहरणानि यथा पटं प्रति तन्तवः समवायिकारणम् एवमेव पटगतरूपं प्रति पटः यथा नाम गुणं प्रति द्रव्यस्य कथं समवायिकारणत्वम् इत्यत्र पञ्च उदाहरणानि द्रव्यं प्रति द्रव्यस्य अवयवावयोः कथं समवायिकारणत्वम् इत्यपि पञ्च पञ्च उदाहरणानि विलिख्य स्थाप्यते चेत् तदानीम् अभ्यासः भवति अवगतः खलु अत्रैव अद्य अत्रैव स्थापनीयम् पुनः श्वः मिलामः।